गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। मातापितृभ्यो नमः। श्रीमन्नारायण रामानुजतिभ्यो नमः। ओम श्रीमते रामानुजाय नमः। ओम नमो వెంకటేశాయ. తుమ్కుంట స్వయంభూ సింహముఖ శ్రీ కళ్యాణ వెంకటేశ్వర స్వామి దేవాలయంలో ప్రతిరోజు కూడా వేదపఠంలో భాగంగా ఈరోజు హరి ఓం స్వాంగృతోసి విశ్వేభ్య ఇంద్రియేభ్యో దివ్యేభ్య పార్థివేభ్యో మనస్వాష్ఠు స్వాహాత్వా శుభః సూర్యాయ దేవేభ్యస్వా మరీచివేభ్య ఉదానాయ త్వాః ఆవాయో భూష శుచిపా ఉపనః సహస్రం తే నియుతో విశ్వవారా उपोते अंदो मध्यमयामि यस्य देवदधिषे पूर्वपेयं वायवे त्वाः इन्द्रवायो इमे सुता उपप्रयोभिरागतम् इन्दवो वामुषन्तिः उपयामगृहीतोऽसि वायवः इन्द्रवायुभ्यां त्वेषते योनि सजोषोभ्यां त्वाः अयं वा मित्रा वरुणा सुतः सोमरुता वृधा ममेदिहा सुतहवम् उपयामगृहीतोऽसि मित्रा वरुणाभ्यां त्वाः राया वय ससवासो मदे महव्येन देवा आयवसेन गावः तां धेनुं मित्रा वरुणा युवं नो विश्वाः दत्तमनपस्फुरन्तीमेषते योनिर्वृतायुभ्यां त्वाः यावाङ्कजा मधुमत्यश्विना शूण्डुतावती तया यज्ञं मिमिक्षतम् उपयामगृहीतोऽस्यश्विभ्यां त्वेषते योनिर्वाद्भिभ्यां त्वा तं प्रत्नता पूर्वधा विश्वधेमता ज्येष्ठतातिं भरिषतः स्वर्विदं प्रतीचीनं मृजनं दोहसे ध्वनिमाशुं जयन्तमनुयासु वर्धसे उपया मृगहीतोः श्रीषण्डाय त्वैषते योनिर्वीरतां बाह्यापमृष्टषण्डो देवास्त्वा शुक्रपा प्रणयन्तनादृष्टासि सुवीरो वीरान् प्रजनयन् वरीयाविरायस्पोषेण यजमानं संजग्मानो दिवा पृथिव्या शुक्रः शुक्रशोचिषा निरस्तः चण्डशुक्रस्याधिष्ठानमसिः अच्छिन्नस्य ते देव सोमसुवीर्यस्य रायुस्पोषस्य ददितारहस्यामसा प्रथमा आसस्कृतिर्विश्ववारास प्रथमो वरुणो मित्रो अग्निः सप्रथमो बृहस्पतिश्चिकित्वास्तस्मा इन्द्राय सुतमा जुहोत स्वाहा त्वं मृन्तु नो होत्रा मद्वोयास्त्विष्टाया सुप्रीताः सुहृताय स्वाहायाडग्नेत् अयं वेनस्योद यत्पुष्णे गर्भाज्योतिर्जराय रजसोऽभिमाने इममुपासङ्गमे सूर्यस्य शिशुं न विप्रामतिभिरिहन्ति उपयामगृहीतोऽसि मर्गाय त्वाः मनो नयेषु हवनेषु दिग्मं विपः शच्या मनुदोद्रमन्ताः आयः शर्या विश्वविण्डुं नो अस्या श्रीनीता अदशं गपस्ता वेशते योनिः प्रजाः बाह्यापमृष्टा मृत्यो देवास्त्वा पन्दिपाः प्रणयन्त्वा नादृष्टासि सुप्रजाः प्रजाः प्रजनयन् वरीयाभिरायुस्पोषेण यजमानं संयन्मानो दिवा पृथिव्या मन्दिः मन्दिशोचिजा निरस्तोऽमर्को मन्दिनोऽधिष्ठानमसिः यो देवादिव्येकादशस्तः पृथिव्या मध्येकादशस्तः अप्सुक्षितोः महिनैकादशस्तते देवासो यज्ञमिमं जुषध्वम् उपयामगृहीतोऽस्याग्रयणोऽसि स्वग्रयणः पाहि यज्ञपतिं विष्णुस्वामिन्द्रियेण पातु विष्णुं त्वं पाह्यपि सवनानि पाहि सोमं पवते सोमपोते स्मे ब्रह्मणे स्मे क्षत्रायास्मै शृण्वते
यजमानाय पवत इष ऊर्जे पवतेद्युः ओषधीभ्य पवते द्यावा पृथिवीभ्यां पवते सुभाताय पवते विश्वभ्यस्ताः देवेभ्य एषते योनिर्विश्वेभ्यस्त्वा देवेभ्यः उपयामगृहीतोऽसीन्द्राय त्वाः बृहद्वते पयस्वत उक्ताव्यं गृह्णामि यत्त इन्द्रबृहद्वयस्तस्मै त्वा विष्णवे त्वेषते योनिरुक्तेभ्यः स्वाहा देवेभ्यः स्वाहा देवाव्यं यज्ञस्याविषे गृह्णामि मित्रावरुणाभ्यां त्वा देवा आव्यं यज्ञस्यायुषे गृह्णामीन्द्राय त्वा देवा आव्यं यज्ञस्यायुषे गृह्णामीन्द्राग्निभ्यां त्वा देवाव्यां यज्ञस्यायुषे गृह्णामीन्द्रावरुणाभ्यां त्वा देवाव्यं यज्ञस्यायुषे गृह्णामीन्द्रा बृहस्पतिभ्यां त्वा देवाव्यं यज्ञस्यायुषे गृह्णामीन्द्रा विष्णुभ्यां त्वा देवाव्यं यज्ञस्यायुषे गृह्णामि मूर्धानं दिवो अरतिं पृथिव्या वैश्वानरम्भुता आजातमग्निं कवि सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः उपयामगृहीतोऽसि ध्रुवोऽसि ध्रुवक्षितिर्ध्रुवानां ध्रुवतमोच्युतानामच्युतक्षित्तम एषते योनिर्वैश्वानराय त्वा ध्रुवं ध्रुवेण मनसा वाचा सोममो नयामि अधान इन्द्र इद्विषो सपत्ना समनस्करद यस्ते दृप्तस्कन्दति यस्ते अशुर्घावच्युतो दिशनयोरुपस्थाद् अध्वर्योर्वा परिवायः पवित्रात्तं ते जुहोमि मनसा वषट्कृतः स्वाहा देवानामुत्क्रणमसिः प्राणाय मे वर्च्योदा वर्चसे पवस्व व्यानाय मे वर्च्योदा वर्चसे पवस्वोदानाय मे वर्च्योदा वर्चसे पवस्व वाचे मे वर्च्योदा वर्चसे पवस्व कतो दक्षाभ्यां मे वर्च्योदा वर्चसे पवस्व श्रोत्राय मे वर्च्योदा वर्चसे पवस्व चक्षुर्भ्यां मे वर्च्योदसो वर्चसे पवेथाम् आत्मने मे वर्च्योदा वर्चसे पवस्वोजसे मे वर्च्योदा वर्चसे पवस्वायुषे मे वर्च्योदा वर्चसे पवस्व विश्वाभ्यो मे प्रजाभ्यो वर्च्योदसो वर्चसे पवेधाम् कोऽसि कथमोऽसि कस्यासि को नामसि यस्य ते नामनन्महि इयं त्वा सोमेनातितृस्मामः भूर्भुवस्वः सुप्रजाभिस्याः सुवीरो वीरी सुशोषः पोषैः उपयामगृहीतोऽसि मदवेत्वोपयामगृहीतोऽसि माधवाय त्वोपयामगृहीतोऽसि शुक्राय त्वोपयामगृहीतोऽसि शुजे त्वोपयामगृहीतोऽसि नमसे त्वोपयामगृहीतोऽसि नभस्याय त्वोपयामगृहीतोऽसि शेः त्वोपयामगृहीतोऽस्यूर्जे त्वोपयामगृहीतोऽसि सहसे त्वोपयामगृहीतोऽसि सहस्याय त्वोपयामगृहीतोऽसि तपसे त्वोपयामगृहीतोऽसि तपस्याय त्वोपयामगृहीतोऽस्य हसस्पतये त्वाः इन्द्राग्नि आगता सुतं गीर्भिर्नभोवरेण्या अस्य पातं दियेशिता उपयामगृहीतोऽसीन्द्राग्निभ्यां त्वेषते इयनिरीन्द्राग्निभ्यां त्वाः अघायेः अग्निविन्दते स्मृणन्ति भर्गिरानुजग येषामिन्द्रो युवासभः उपयामगृहीतोऽस्यग्नीन्द्राभ्यां त्वैषते योनिरग्नीन्द्राभ्यां त्वाः ओमासर्षिर्षिणी द्रुतो विश्वे देवा अगतः द्वाश्वाः सोधाशुतः सुतम् ॐ उपयामगृहीतोऽसि विश्वेभ्यः स्वा देवेभ्यः एषते योनिर्विश्वेभ्यः स्वा देवेभ्यः विश्वे देवास आगतः शृणुतामा इमा हवं येदं वर्निर्निशीततः उपयामगृहीतोऽसि विश्वेभ्यः स्वा देवेभ्य एषते योनिर्विश्वेभ्यः स्वा देवेभ्यः इन्द्रमरुत इह पाहि सोमं यदाशार्याते अपिबः सुतस्य तव प्रणीत तव शूरा शर्मन्ना विवासन्ति कवयः सुयज्ञा उपयामगृहीतोऽसीन्द्राय त्वा मरुत्वत ईशते योनिरिन्द्राय त्वा मरुत्वते मरुत्वन्तं वृषभं वा वृधाना मकवारिं दिव्यशासमिन्द्रं विश्वासाहमवसे नूतनायोग्रसहोदामिह तहुवेम
उपयामगृहीतोऽसीन्द्राय मरुत्वत ईशते योनिरिन्द्राय मरुत्वते उपयामगृहीतोऽसि मरुत्वान्तोजसे सजोषा इन्द्रसगनो मरुद्भिः सोमं पिबवृत्रः शूरविद्वान् जहि शत्रोरपमृदो नृपस्वाधा भयं कृणिः विश्वतो नः उपयामगृहीतोऽसीन्द्राय मरुत्वत एषते योनिरिन्द्राय मरुत्वते मरुत्वा इन्द्रवृषभोरणाय पिबा सोममनुश्रुतं मदाय आसीञ्च स्वजठरे मज्ज ऊर्मीन्त्वा राजासि प्रतिपत्सुतानाम् उपयामगृहीतोऽसीन्द्राय मरुत्वता एषते योनिरिन्द्राय मरुत्वते मह इन्द्रोऽन्नृपदाचिर्षिणी प्रा उत निर्वाह आमीन सहोभिः अस्मद्र्यग्वा आवृधे वीर्यायोरुः पृदो सुकृतः कर्तभिर्ज्योत् उपयामगृहीतोऽसि महेन्द्राय त्वेषते योनिर्महेन्द्राय त्वाः महा इन्द्राय ओजसा पर्जन्यो वृष्टिमा इव सोमैर्वत्सत्यवावृधेः उपयामगृहीतोऽसि महेन्द्राय त्वेषते योनिर्महेन्द्राय त्वाः औदित्यं जातवेदसं देवं वहन्ति केतवः दुषे विश्वाय सूर्यस्वाहा चित्रं देवानामुदगादनेकं चक्षुर्नित्रस्य वरुणस्याग्ने आप्राज्या वा पृथिवी अन्तरिक्षसूर्य आत्मा जगतस्तुष्टस्य स्वाहा आग्नेयनय सुपधाराये आस्मान् विश्वानि देवा वयुनानि विद्वान् ययोज्यस्मञ्जहूरानमेनो भूयिष्ठान्ते नमः उक्तिं विधेम स्वाहा अयं नो अग्निर्वरिवस्कृणोत्पयं मृतः पुरः एतु प्रबिन्दन् अयं वाजाञ्जयतु वाजसातावय शत्रुज्येतु झर्जुषाणाः स्वाहा रूपेण वो रूपमभ्यागां दुदोवो विश्ववेदा विभजतो ऋतस्य पदा प्रेतचन्द्रदक्षिणा विश्वस पश्यन्तरिक्षं यतस्व सदस्येः ब्राह्मणमध्येः विधेयं पितृमन्तं पैतृमत्योमशिमार्ज्येया सुधातु दक्षिणम् अस्मद्भ्राता देवत्रा गच्छतः प्रदाता रमाविशतः अग्नये त्वामह्यं वरुणो ददातु सोमृता त्वमशीयायुर्धात्रः एदिमयोमह्यं प्रतिगृहीते रुद्राय त्वामह्यं वरुणो ददातु सोमृता त्वमशीय प्राणो धात्र एदेवयोमह्यं प्रतिगृहीत्रे बृहस्पते त्वामह्यं वरुणो ददातु सोमृतत्वमशीयत्वागात्र एदिमयोहमह्यं प्रतिगृहीत्रे यमाय त्वां मह्यं वरुणो ददातु सोमृतत्वमशीयः हयोधात्राः एदिवयोमह्यं प्रतिगृहीते गोदात् कस्माः आदात् कामोदात् कामायादात् कामोदात् कामः प्रतिगृहीता कामैततेः ओम शांति शांति शांति।